हरिः ओं सुप्रभातं नमांसि। स्वस्ति सर्वेभ्यः। 26-2000 अब्दे मे मासस्य 14 दिनाङ्कः। कलियुगाब्दः 28-100 श्रीपराभव नाम संवत्सरः। उत्तरायणं वसन्तऋतुः। वैशाखः मासः। सौरमानरीत्या मेषमासस्य 31 दिनं। कृष्णपक्षः। तिथिः द्वादशी। वासरः बृहस्पतिवासरः। नक्षत्रं रेवती। योगः प्रीतिः। करणं तैतिलः। तदुपरि गरजः। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः दीनानुकम्पायुक्ताः दानशीलाः धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।